श्री हनुमद रक्षा स्तोत्रम्। वामे करे वैरिविदं वहन्तं शैलं करे संकलहारटङ्कं दधानमच्छाच सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटले कृत्कपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पावमाननन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभ्र्यां कलशे मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलदयशंशोभि मुखाम्बभोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं करे संकलहारटङ्कं दधानमच्छाच सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटले कृत्कपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पावमाननन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभ्र्यां कलशे मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलदयशंशोभि मुखाम्बभोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं करे संकलहारटङ्कं दधानमच्छाच सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटले कृत्कपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पावमाननन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभ्र्यां कलशे मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलदयशंशोभि मुखाम्बभोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं करे संकलहारटङ्कं दधानमच्छाच सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटले कृत्कपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पावमाननन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभ्र्यां कलशे मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलदयशंशोभि मुखाम्बभोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं करे संकलहारटङ्कं दधानमच्छाच सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटले कृत्कपोलमस्तकं
दिव्यहेमकदलीवनान्तरे भावयामि पावमाननन्दनम् उद्यदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोभ्र्यां कलशे मारुतात्मजम् वामहस्ते महाकृच्छ दशाशकरमर्दनम् उद्यदीक्षणकोदण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलदयशंशोभिमुखाम्बभोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं करे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलतविषा पाटले कृत्कपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पावमाननन्दनम् उद्यदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोभ्र्यां कलशे मारुतात्मजम् वामहस्ते महाकृच्छ दशाशकरमर्दनम् उद्यदीक्षणकोदण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलदयशंशोभिमुखाम्बभोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं करे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलतविषा पाटले कृत्कपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पावमाननन्दनम् उद्यदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोभ्र्यां कलशे मारुतात्मजम् वामहस्ते महाकृच्छ दशाशकरमर्दनम् उद्यदीक्षणकोदण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलदयशंशोभिमुखाम्बभोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं करे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलतविषा पाटले कृत्कपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पावमाननन्दनम् उद्यदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोभ्र्यां कलशे मारुतात्मजम् वामहस्ते महाकृच्छ दशाशकरमर्दनम् उद्यदीक्षणकोदण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलदयशंशोभिमुखाम्बभोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं करे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलतविषा पाटले कृत्कपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पावमाननन्दनम् उद्यदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम्
अभयं वरदं दोभ्र्यां कलशे मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उद्यदीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलदयशंशोभि मुखाम्बभोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं करे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटले कृत्कपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पावमाननन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभ्र्यां कलशे मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उद्यदीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलदयशंशोभि मुखाम्बभोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं करे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटले कृत्कपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पावमाननन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभ्र्यां कलशे मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उद्यदीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलदयशंशोभि मुखाम्बभोजं हरिं भजे इति श्री हनुमद्रक्षास्तोत्रं सम्पूर्णम्।